श्री बटुक भैरव अष्टोत्तर शतनाम स्तोत्रम्। ओम भैरवाय नमः। ध्यानम्। वंदे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम्। ओम भैरवाय नमः। ध्यानं समर्पयामि। ओम भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयोडिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ओम भैरवाय नमः। ओम भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयोडिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो
दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो
मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना
भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः
क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत्
रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयोडिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयोडिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः
त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः
अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वष्कृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान्
नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्ष्याकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्
त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनी वशकृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी चतुर्लोकभृत् त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः
भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डे च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहमुण्डविभूषणः बलिभुङ्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिकान्तः कामिनी वष्कृद्वशी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवाय नमः।